ஒரு தடவை சொல்றேன் அது வந்து ரெண்டு தடவை ரிப்பீட் பண்ணும் பாராயணம் கிளாஸ் ஸ்ரீ ஸ்ரீகுருபியோ நம ஹரி ஓம் சிவசக்தியுக்தோ ரெண்டு தடவை சக்திரபவி यदि भवति शक्त प्रभवितुं शिवस्यक्त्या यदि भवति शक्त प्रभवितुं शिवस्यक्त्या युक्तो नचे देवं देवो रखलु कुशलस्पन्दितुमपि नचे देवं देवो न खलु कुशलस्पन्दितुमपि देवं देवो न खलु अत हरिहरविरिञ्चादिभिरपि अत हरिहरविरिञ्चादिभिरपि हरिहर हरिहरविरिञ्चादिभिरपि अतस्त्वामाराध्यां हरिहर प्रणन्तुं स्तोतुं वा काथमा कृता पुन्यप्रभवती प्रनंतुम्स्तो तुम्वा काथमा कृता पुन्यप्रभवती प्रणन्तुं स्तोतुं वा कथमकृत पुण्यः प्रभवति म्लोक एक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अत स्त्वामाराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति तनीयां सम्पां सुम् तनी तव चरणपङ्गेरुह भवम् नी यां सं पां सुं तव चरणपङ्गेरुहभवम् यां सं पां सुं तव चरणञ्चिस्सञ्चिन्वन् विरिञ्चिस्सन्

शौरिः कथमपि सहस्रेण शिरसां कथमपि सहस्रेण वहत्येनं शौरि कथमपि सहस्रेण शिरसाम्

तव चरणपङ्गेरुहभवम् विरिञ्चिः सञ्चिन्वन् विरचयति लोकान विकलं वहत्येनं शौरि क्षतमपि सहस्रेण शिरसा हरः संक्षुद्यैनं भजति भसितोद्धूलनविधिम् मूनावद् अविद्यानामन्तस्तिरद्वीपनगरी अविद्यानामन्तस्तिमिरमिहिरद्वि जडानां चैतन्यस्तपगमकरन्तश्रुतिझरी आम आं चैतन्यस्तभग दरिद्रानिका चिन्तामणिगुणनिका जन्मजलधौ दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्ना

מורরিপুవరాహస్య భవతి నానాం దంష్ట్రా మూర్రిపువరాహస్య భవతి ఒన్నില నుండి మూనేల్లరుమే చేంది చెలువుం 1 2 3 స్టార్ట్ శివశక్त्यायुक्तो यदि भवति शक्त ప్రభవితุม నజే దేవం దేవో నఖలు కుశలస్పందితుమపి अतस्त्वामाराद्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति तनीयां सम्पां सुं तव चरणपङ्गेरुहभवम् विरिञ्चिः सञ्चिन्वन् विरचयति लोकानविकलम् वहत्येनं शौरी कथमपि सहस्रेण शिरसां हरः संशुद्ध्यैनं भजति भसितोद्धूलनविधिम् अविद्यानाम् अन्तस्मिरमिहिरद्वीपम् जडानां चैतन्यस्थभगमगरेन्दुश्रुतिजरे दरिद्राणां चिन्तामणिगुणनिका जन्म जलदौ ாம் மூணாவதுல மூணாவது லைன் மட்டும் திருப்பி ரிபீட் பண்றேன் தரிஜன்ம ஜலத நோடு திரவ தரித்ராணாம் சிந்தாமணி குண निमग्नां मुररिपुवराहस्य भवति ज्ञानां दंष्ट्रा मुररिपुवराहस्य भवति मिदि अस् पलम् हरि ओम्